न्धाकारं भुजगशयनं पद्माभं तु विश्वाकारं गगनसदृशिं मेघवर्णम् शुभाङ्गं लक्ष्मि कमलमयनं योगि देव्यानगम्यं वन्दे विष्णुं भवविहरं त्रुलोकैकनाथं सशङ्गचक्रं जगरेटकुण्डलं धमीलवस्त्रं सह रवक्षस्तलकौतुपश्रीं न मां विष्णुं विरधागतमाले गेशामी लिङ्गे चक्रे जनन्दके श्रीमन्नारायणो विष्णु बाहुलीपुविराक्षतु अष्टो लिङ्गी महिषिनी दशङ्कचक्रां नरशोलारयीं तां दिव्ययोगीं दहा दुर्गाम् दव चरणमहम भवति दुर्गाम् भगवती धयाये मूलमन्थादि वणाम वाणी लक्ष्मी महादेवी महामाया विचिंतय महीचक्नेन राजा मुञ्जो सिंहवाहिनी तिमवाहिने नाना वास्तवेंदिय जसवग्राम वा दुर्गां नारिशंकर रमणमान